नमस्ते। सर्वेषाम् आगतानां स्वागतं करोमि। प्रार्थनया वयम् आरम्भं कुर्मः। सरस्वती वन्दना। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारसार परमामाद्यां जगद्व्यापिनीं, वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां, वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये, जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। सर्वेषां पुनः स्वागतं करोमि। एक निमिषम्। बहु बैकग्राउंड सम्यक् दृश्यते वा न? अस्तु। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमसर्गस्य अध्ययनं प्रचलन् अस्ति। कृपया सर्वे म्यूट् भवन्तु। एतावत्पर्यन्तं 44 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। गतवर्गे पठितानां त्रयाणां श्लोकानां कृपया वयं तस्य पुनरावर्तनं कृत्वा अद्यतनश्लोकानाम् अध्ययनं प्रारम्भं कुर्मः। सुदक्षिणादिलपयोः गुरोः वसिष्ठस्य आश्रमं प्रति गमनं कविः वर्णयति। इदानीं तस्मिन् 41 श्लोके सारसाः डयमानाः आसन्। स्क्रीन न दृश्यते। मया किमपि शेर् न कृतं। मामेव पश्यन्तु एव एतावत्पर्यन्तम्। सारसाः डयमानाः भवन्ति इति वर्णयति कविः। 44 श्लोके पवनस्य अनुकूलत्वं कविः वर्णयति। कथं पवनः अपि इच्छति यत् सुदक्षिणादिलिपयोः कामनापूर्ति भवेत्। तयोः मनोकामना का आसीत्? सन्तानप्राप्तेः कामना आसीत्। तर्हि पवनः अपि प्रार्थनासिद्धिसंशिनः आसीत् इति कविः वदति। अनन्तरं 44 श्लोकस्य पारायणम् अहं करोमि। कृपया शृण्वन्तु सर्वे। पवनस्यानुकूलत्वात् प्रार्थना सिद्धिसंशिनः, रजोभिस्तुरगोत्कीर्णैरसृष्टालकवेष्टनौ। पवनः यस्यां दिशि रथः गच्छति तस्यां दिशि एव वाति। अतः मार्गस्य रजांसि सुदक्षिणादिलिपं न तिष्ठन्ति। पुनः सुदक्षिणायाः अलकाः इत्युक्ते केशाः, तथा च दिलीपस्य वेष्टनं शिरस्त्राणं मलिनः न भवेत् न भवत्, यतोहि पवनस्य अनुकूलत्वम् आसीत् इति कविः वर्णयति।
परन्तु अत्र पवनस्य अनुकूलत्वं शुभचिह्नम् इति सूचयति। पुनः यदा मार्गे तौ गच्छतः तस्मिन् समये तडागः अपि आगच्छति। सरोवरेषु कमलानि अपि सन्ति। कमलानां सुरभियुक्तपवनः अपि वाति। मन्दं मन्दं सुरभियुक्तपवनः अपि वाति। सरसीश्वरबिन्दानां विचिविक्षोभशीतलम् आमोदम् उपजिघ्रन्तौ श्वनिःश्वासानुकारिणम्। के कमलानाम् आमोदम् इत्युक्ते सुगन्धं कीदृशी आसीत् इति कविः वर्णयति। विचिविक्षोभशीतलम्, विचि इत्युक्ते तरङ्गानां विक्षोभेन, तरङ्गानां सञ्चलनेन, कंपनेन किञ्चित् शिथिलीभूतः इति आमोदं, शीतीभूतम् आमोदम् आसीत्। पुनश्च श्वस्य श्वासनिश्वासस्य अनुकूलः अपि आसीत्। तथा भवन्तः कदाचित् जानीयुः, अस्माकं आयुर्वेदशास्त्रे अस्माकं वाम तथा नाडी इति वदति खलु सर्वे। चन्द्रनाडी सूर्यनाडी च अस्माकं श्वासनिश्वासः कुरुतः इति। वामनासिकायाम् अस्माकं चन्द्रनाडी भवति, दक्षिणनासिकायां सूर्यनाडी भवति। यथा भवन्तः सर्वे कुत्रचित् कदापि परिवेषणं कर्तुं शक्नुवन्ति। दिवासमये अस्माकं दक्षिणनासिकातः वयं श्वासनिश्वासं कुर्मः। सामान्यरूपेण रात्रौ वयं वामनासिकातः वयं श्वासनिश्वासः कुर्मः। यथा किमपि दोषः जातः भवति तर्हि किं भवति, पुनः रिवर्स् भवति। यदा वामनासिकातः वयं यदा दिवासमये यदि वयं श्वासं स्वीकुर्मः तर्हि सम्यक् न भवति। वयं किञ्चित् दिनकाले अपि वयं किञ्चित् श्रान्ता भवामः अथवा वयं निद्रामः इति वयं वक्तुं शक्नुमः। रात्रौ यदि सूर्यनाडी प्रवहति तर्हि वयं निद्रां कर्तुं न शक्नुमः। अतः कविः अपि वर्णयति तयोः इत्युक्ते सुदक्षिणादिलीपयोः नाडी इत्युक्ते श्वासोश्वास अपि सम्यक् आसीत्। So it explains their particular companionship of the couple. The Kavi tries to explain the companionship of the couple. And why does it compare to because it is coming from the Kamala, and why it is not, so it is saying that it is Sheetalam, which is Vikshobha Sheetalam, little bit colder than otherwise. If you go very nearby and try to get the fragrance, it may be very good fragrance from the distance, but if you go nearby, it may be displeasant to our nose. But here it is what Kavi tries to explain is, even if we go nearby and samipatah api vayam jigramah, tarhi tada tasmin samaye api vayam tasya amodam eva vayam prapnumah, न तु किञ्चित् क्लेशः अनुभवामः। पुनश्च यदा तौ गच्छतः केवलं वनानि एव ते न प्राप्नुवन्तः, ग्रामः अपि आगच्छति। कदाचित् ते ग्रामाः विप्रेभ्यः दानं मार्गेण तौ सुदक्षिणा दिलीपौ दत्तवन्तः। अहं श्लोकं वदामि। ग्रामेष्वात्मविसृष्टेषु युपचिह्नेषु यज्वनाम् अमोघाः प्रतिगृह्णन्ता वर्घ्यानुपदमाशिषः। ग्रामेषु यदा कुत्रचित् यज्ञशालाः भवति, तत्र यदा यागाः भवन्ति, तत्र यज्ञशालासु गत्वा ते पूजाविधिं कृतवन्तौ, विप्राणाम् आशीर्वादम् अपि स्वीकृत्य
तेभ्यः दानं दत्वा सफलाः अमोघाः इत्युक्ते सफलाः आशीर्वादाः सम्प्राप्तौ तौ दम्पती पुनः वसिष्ठस्य आश्रमं प्रति गतवन्तौ। एतावत् पर्यन्तं वयं गतवर्गे पठितवन्तः। इदानीं पञ्चचत्वारिंशत् श्लोकात् आरभ्य वयं आरम्भं कुर्मः। अहं शेर् करोमि। सर्वे द्रष्टुं शक्नुवन्ति इति मन्ये। नमस्ते महोदय। नमस्ते महोदय। अस्तु, सम्यक् दृश्यते। तत्र केवलं यथा ग्रामाः भवन्ति तत्र केवलं विप्राः एव न भवन्ति खलु, सामान्यग्रामीणः ग्रामजनाः अपि भवन्ति, गोपालकाः अपि भवन्ति। यदा ते ज्ञातवन्तः यत् राजा राज्ञी आगतवन्तौ इति श्रुत्वा ते जनाः अपि किमपि उपहारं ताभ्यां दातव्यम् इति मनसि विचिन्त्य किमपि उपहारं स्वीकृत्य ते आगतवन्तः। कदाचित् सर्वे धनिकाः स्युः, किञ्चित् निर्धनाः तेषु निर्धनाः अपि आसन्। अतः तेषां समीपे किं भवितुम् अर्हति। यदा ते सर्वे गोपालकाः आसन्, क्षीरम् अथवा तु तस्मात् उत्पादितं घृतं, सद्य निर्मितं घृतं ते स्वीकृत्य म्यूट् भवन्तु कृपया। ते स्वीकृत्य राजभ्याम् अथवा दत्त्वा, एकनिमिषं कृपया म्यूट् भवन्तु। राज्ञे दातुं ते सर्वे समागताः। अत्र श्लोकं वयं साक्षात् श्लोकं पठामः, अनन्तरं तस्य अन्वयः क्रमं वयं पठामः। हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम्। हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम्। हय्यङ्गवीनम् आदाय, ह्यः गोदोहनं कृतं तं क्षीरं तस्मात् क्षीरात् अद्य सद्य निर्मितं घृतम् अथवा तु नवनीतं स्वीकृत्य ते सर्वे ग्रामजनाः, ग्रामवृद्धाः राजानं सत्कारं कुर्वन्ति। राजा राज्ञी अपि जानन्ति यत् ते अस्माकं सम्माननं करोति। अत्र राजा राज्ञी अपि तान् घोषवृद्धान् पृच्छन्ति। सामान्यतया वयं जानीमः यत् ये ग्रामवासिनः सन्ति ते अस्माकं वनस्पतिवृक्षविषये अस्मत्कृते अधिकं जानाति। वृक्षस्य नाम किं, वृक्षस्य फलानां गुणाः के गुणाः सन्ति, अवगुणाः सन्ति, केषान् वृक्षाणां पर्णानि अपि खादितुं शक्नुमः न खादितुं शक्नुमः, एतदपि ते पश्चात् तेषां औषधिगुणाः अपि ते जानीयुः। अतः राजा पृच्छति, तां घोषवृद्धान् पृच्छन्ति, अस्य नाम किम्, अस्य गुणदोषः कः इति पृच्छति। अत्र घोषवृद्धान् इत्युक्ते घोष वयं
एक ग्राम अपि स्वीकर्तुं शक्नुमः। सामान्यरूपे घोषयन्ति गावः, यस्मिन् स्थाने गावः सन्ति यत्र ते शब्दायन्ते, घोषन्ते, किमपि तेषां शब्दं करोति इति, तस्मिन् स्थाने ये वृद्धाः सन्ति ते अपि समागताः इति घोषवृद्धान्, घोषेषु वृद्धाः उपस्थितान्, वन्यानां वने भवाः वन्याः, मार्गशाखीनां, शाखीनाम् इत्युक्ते वृक्षाणां, मार्गे ये वृक्षाः भवन्ति तेषां नामधेयम् इत्युक्ते नामानि तौ दम्पती पृच्छन्तौ अग्रे गतवन्तौ। अस्तु, अस्मिन् श्लोकस्य अर्थः, अस्य श्लोकस्य अर्थः सरलः एव। यदि किमपि प्रष्टव्यं चेत् पृच्छन्तु। पदच्छेदः का करोति? रक्षा भगिनी पदच्छेदः करोति खलु? श्लोक न आगच्छति, कृदन्तपदानि आगच्छति। अत्र हैयङ्गवीनमादाय अत्र पश्यतु, न दृश्यते वा? न यदा अहम् उपरि करोमि तत्र तस्मिन् समये तु पदच्छेदः अपि दृश्यन्ते। अस्तु, वदतु। दृश्यते वा? पदच्छेदः यत् मया लिखितम् इति न पश्येयुः सर्वे। न सत्यं न दृश्यते। If you increase the size of the font, they will not be able to see the padacheda. इदानीं हय्यं वीणाम् आदाय घोषवृद्धान् उपस्थितान् नामधेयानि पृच्छन्तो वन्यानां मार्गशाखिनाम्। उत्तमम्, उत्तमम्। अस्मिन् श्लोके सन्धयः सन्ति वा? आम्, अस्ति। वदतु। हय्यङ्गवीनम् इति संयुक्तपदम्, एकमेव पदमस्ति। हय्यङ्गवीनम् आदाय, तत्र तु सन्धि न भवेत्। न भवेत्, तत्र सन्धि न भवेत्। घोषवृद्धानाम् उपस्थितान् सन्धि अस्ति वा अत्र? No. घोषवृद्धान् उपस्थितान्। अत्र सन्धि अस्ति वा? नास्ति। नास्ति। अनन्तरं द्वितीया पङ्क्तौ पठतु। तस्यामस्ति वा? नामधेयानि नामधेयानि समस्तपदमस्ति। पृच्छन्तौ वन्यानां मार्गशाखिनाम्, अत्र अपि सन्धि नास्ति। एकमेव सन्धि अस्ति अत्र, अनुस्वारसन्धिः। परं साधारणरूपेण वयं न स्वीकुर्मः। वयं सर्वस्मिन् श्लोके, सर्वेषु श्लोके एव भवन्ति। अत्र वेरी कॉमन सन्धि, वी डोंट टेक इट, परन्तु अस्ति अनुस्वारसन्धिः। मया यत् अर्थः उल्लिखितः भवन्तः सर्वे अवगन्तुं शक्नुवन्ति खलु?
अर्थस्य अवगमनं भवति खलु? हयङ्गवीण इति पदस्य अर्थम् अहं न जानामि। हय्यङ्गवीण इत्युक्ते as we say in Angla bhashayam, fresh घृतं, fresh what you say, or navanitam अथवा घृतं, butter or घृतं. Both. We can take both because Hayyangavinam is both. Actually, Hayyangavinam is basically related to the milk which has been drawn yesterday. From that, there has been vikara. No? From milk the products? Can we say milk products? No. Here it is either a navanitam or घृतं. It is specific. So, yastana godohanasya vikarah. पश्यन्तु, दुग्धं गोपालः दोग्धि, अनन्तरं दुग्धात् दध्नः भवति, दधि भवति खलु, दध्नः तक्रं भवति, पुनः तक्रात् नवनीतं भवति, नवनीतात् घृतं लभ्यते खलु. तर्हि अत्र पश्यतु, दुग्धस्य विकाराः भवन्ति. अत्र फाइनल प्रोडक्ट यदा वयं वदामः चेत् घृतमेव. अत्र ते किं वक्तुम् इच्छन्ति, ये गोपालकाः सन्ति, कदाचित् ते सर्वे निर्धनाः स्युः, अतः तेषां कृते घृतमेव सम्पत् इति ते वस्त्राणि यदा राजा आगच्छति चेत् कथं अहं वस्त्रं दातुं शक्नोमि इति ते मनसि चिन्तयितुमपि न शक्नुवन्ति. अतः तेषां समीपे यत् किमपि सम्पदस्ति तां स्वीकृत्य ते सर्वे आगच्छन्ति. अत्र राजा राज्ञी च तान् पृच्छन्ति. अत्र मार्गस्य वृक्षाणां नामानि पृच्छन्ति, पुनः वनस्पतयः गुणः दोषान् पृच्छन्ति. यथा पूर्वम् उक्तं यत् ते ये ग्रामवासिनः सन्ति, अस्मत् ऋते अधिकं प्रकृतिविषये जानन्ति. अतः तान् राजा राज्ञी च पृच्छन्तः. अत्र पश्यन्तु, पृच्छ इति द्विकर्मक धातु अस्ति. अतः घोषवृद्धान् उपस्थितान् मार्गशाखी, अत्र नामधेयानि कर्मद्वयं भवति. one is a गौण कर्म and one is a मुख्य कर्म. यथा वयं व्याकरणंशान् पठामः तस्मिन् समये अहं पाठयामि. अस्तु, ग्रामवृद्धाः राज्ञे उपहारार्थं नवनीतम् अथवा घृतं गृहीत्वा समुपस्थिताः. तौ दंपती तान् वृद्धान् मार्गे स्थितानां वन्यवृक्षाणां नामानि पृच्छन्तौ अग्रे वसिष्ठस्य आश्रमं प्रति गतवन्तौ. अस्तु, भावार्थः यत्र लिखितमस्ति. दंपती यथा विप्रेभ्यः आशीर्वादान् गृहीतवन्तौ तथैव लघुग्रामेभ्यः आगतेभ्यः वृद्धेभ्यः प्रीत्या प्रदत्तं सद्यो निर्मितं घृतं, हय्यङ्गवीनं सद्यो निर्मितं घृतम् अपि गृहीतवन्तौ. प्रकृतिप्रियाः ग्रामीणाः खग मृग तरून् बन्धुवत् परिचिन्वन्ति इति विदितमेव. खग मृग तरून्. खग इत्युक्ते पक्षिणः, मृग इत्युक्ते किं वदामः, प्राणिनः. तथा तरून् वृक्षविशेषः वृक्षाः वनस्पतयः ते सन्ति. तस्मिन् विषये जानन्ति, सम्यक् रीते जानन्ति. परिचिन्वन्ति इति शब्दः अत्र प्रयुक्तम्. परिचिन्वन्ति इत्यर्थे किम्?
ते सम्यक् जानन्ति, जान सम्यक् जानन्ति। अतः जिज्ञासु तौ दंपती तान् ग्रामवृद्धान् मार्गवृक्षाणां नामानि पृच्छन्तौ आश्रमदिशि गयतुः जग्मतुः। ओके, एतावत् पर्यन्तं कोऽपि प्रश्नः स्यात् चेत् पृच्छतु। कोऽपि प्रश्नः नास्ति महोदय, वदतु। हयङ्गवीनम् इत्युक्ते I can say fresh milk. Not fresh milk. Fresh, What he said, Hayangavinam yesterday's. basically is mean yesterday drawn milk. So Okay. they are getting, basically Hayangavinam is here used to make I mean either a freshly drawn, freshly made, but sorry, ghee. But what you say? Ghrutam. Okay. So So milk how is yesterday's, can we? but the ghrutam Yes. is today's, like Yes. fresh. Unless and until we draw the milk yesterday, we cannot make ghrutam today because there is the whole process is there. Process. It will take Yes. time. Yes, I understood. Dhanyavada. So Hayangavinam, something related to here. Here abhavat iti. Here godohan abhavat. Tasmat kshirat adya ghrutam nirmanam bhavati. Sadhya nirmitam ghrutam. अन्य कोऽपि प्रश्नः? न। अस्तु। तर्हि आङ्ग्लभाषायां they inquired of the aged cowherds that came to them with fresh ghee or clarified butter, the names of the wild trees by the roadside. That is the English meaning, in the simplest way put possible. Now, अन्वयार्थः वयं पश्यामः। प्रत्येकस्य पदस्य विवरणं। हय्यङ्गवीनं ह्यस्तन गोदोहनात् प्राप्तात् क्षीरात् निर्मितं घृतम्। ह्यस्तन गोदोहनात् प्राप्तात् क्षीरात् निर्मितं घृतम्। Fresh ghee prepared from yesterday's milk. आदाय गृहीत्वा उपस्थितान् समागतान् घोषवृद्धान् आभीरपल्लीषु। आभीर इत्युक्ते गोपालकानां स्वल्पग्रामः। ये वृद्धाः तान् ग्रामवृद्धान्। That little small villages that come on the road by the roadside, they also went down and met the cowherds and taken whatever they were offered by them. अत्र घोषवृद्धान् इत्युक्ते घोषः घोषन्ति अथवा शब्दायन्ते गावो यस्मिन् सह गोपग्रामः अथवा गोपगृहम्। वयं लघुग्राम अपि वक्तुं शक्नुमः। गोशाला यदापि तस्मिन् अर्थे अपि भवति। वन्यानां वनप्रदेशस्थानं वने उत्पन्नानां मार्गशाखीनां मार्गे वृक्षाणां नामधेयानि नामानि पृच्छन्तौ जिज्ञासमानौ ज्ञातुम् इच्छन्तौ तौ जग्मतुः। अस्तु, अस्मिन् सन्देहः वर्तते वा? न। अन्ये जनाः अपि वक्तुं शक्नुवन्ति। महोदय, क्षम्यतां, पृच्छन्तौ इत्युक्ते तत्र शत्रुप्रत्ययः अस्ति वा? तस्मिन् वयम् आगच्छामः, परन्तु शत्रन्तः एव। वाक्यविश्लेषणं कुर्मः। आदौ क्रियापदं जग्मतुः वयम् अध्याहृतम्, अस्माभिः अध्याहृतम्। प्रथमा विभक्ति, इदानीं विभक्तयः तथा वाक्यविश्लेषणं विभक्ति केन कारणेन अस्माभिः कर्तव्यं भवति इति चेत् अन्वयः
सरलः भवति। यदा यदा वयम् आदौ यदा वयं क्रियापदं स्वीकुर्मः, क्रियापदं वयं प्रश्नं पृच्छामः, कः करोति, किं करोति, केन करोति, कस्मै करोति, कस्य करोति, कस्मात् करोति, एतादृशान् यदा वयं प्रश्नान् पृच्छामः चेत् अन्वयः सरलो भवति। अतः पुनश्च समान विभक्तौ यानि यानि पदानि सन्ति तानि वयं सम्यक् रूपे स्थापयितुं शक्नुमः। साधारण रूपेण किं भवति, यदा समान विभक्ति भवति चेत् एक विशेष्यं भवति, अनत् विशेषणानि सन्ति, तस्य विशेषणानि भवितुम् अर्हन्ति। यदा अत्र वयं पश्यामः, तौ इति अस्माभिः अध्याहृतं पृच्छन्तौ। अस्तु, पृच्छन्तौ एतदपि शत्रान्तरूपं यदा भगिनी उक्तवती। द्वितीया अस्ति हैय्यङ्गवीनम् उपस्थितान् घोषवृद्धान् नामधेयानि। अस्तु, घोषवृद्धान् तस्य विशेषणमस्ति उपस्थितान्। अस्तु, षष्ठी मार्गशाखिनां वन्यानां। षष्ठी सम्बन्धः अव्ययम् आदाय लबन्तपदम् अस्ति चेत् तस्य कापि विभक्तिः न भवति। अवगम्यते वा? सन्देहः नास्ति खलु? नामधेयानि नामानि एव, नामधेयानि तु नामानि एव, परन्तु श्लोके नामधेयानि इति पदं प्रयुञ्जितः, अतः अत्रापि लेखनीयम्। इदानीं पश्यन्तु, चित्रमाध्यमेन वयम् आकाङ्क्षा कुर्मः। कथं भवति? एकं कोऽपि कर्तुम् इच्छति वा आकाङ्क्षा? चित्र तु सम्यक् दृश्यते एव। दृश्यते खलु? करोतु। वयम् एतावत् पर्यन्तं बहून् श्लोकान् अधीतवन्तः। जग्मतुः, कौ जग्मतुः, तौ यानी दंपति, राजा रागिनी, तौ जग्मतुः। कीदृशौ आदाय, कीदृशौ जग्मतुः आदाय, न आदाय, अव्ययम् आदाय is related to the gramajanah, not not the jagma. सुदक्षिणादिलिपम्। कौ जग्मतुः कौ पृच्छन्तु, पश्यन्तु, अत्र एकम् अहम् उदाहरणं ददामि। कौ जग्मतुः अद्य द्विवचने अस्ति चेत् तौ जग्मतुः अस्माभिः अध्याहृतम्। इदानीं किं कुर्वन्तौ जग्मतुः? पृच्छन्तौ जग्मतुः। किं कुर्वन्तौ? पृच्छन्तौ। इदानीं पृच्छन्तौ इति द्विकर्मक धातुः अस्ति चेत् कर्मद्वयं भवति, गौणकर्म मुख्यकर्म। इदानीं कान् पृच्छन्तौ जग्मतुः? घोषवृद्धान् पृच्छन्तौ जग्मतुः। इदानीं पुनः कीदृशान् घोषवृद्धान् उपस्थितान् घोषवृद्धान् पृच्छन्तौ जग्मतुः। इदानीं मुख्यकर्मम् आगच्छति। किं पृच्छन्तौ जग्मतुः? नामधेयानि पृच्छन्तौ जग्मतुः। पुनः तस्य षष्ठीसम्बन्धः केषां नामधेयानि? मार्गशाखीनां नामधेयानि। पुनः कीदृशान् कीदृशाणां मार्गशाखीनां? वन्यानां मार्गशाखीनां नामधेयानि पृच्छन्तौ तौ जग्मतुः। इदानीम् अत्र ये जनाः समुपस्थिताः ग्रामजनाः घोषवृद्धाः, इदानीं किं कृत्वा
ते उपस्थिताः सन्ति। अस्माभिः प्रश्नः प्रष्टव्यः खलु। उपस्थिताः उपस्थितान् इति पृच्छन्ति। किं कृत्वा? आदाय। आदाय इत्युक्ते स्वीकृत्य। किं कृत्वा प्रश्नः अस्ति। हाँ, किं कृत्वा उपस्थितान् घोषवृद्धान् पृच्छन्तौ दम्पती गतवन्तौ इत्युक्ते आदाय स्वीकृत्य। इदानीं पुनः किं स्वीकृत्य? हैय्यङ्गवीनम् आदाय घोष उपस्थितान् घोषवृद्धान् नामधेयानि अथवा वन्यानां मार्गशाखिनां नामधेयानि पृच्छन्तौ तौ जग्मतुः। So we have to relate each and every padam with each other, and that is the reason we do the anvaya, the cross order, as we say. साधारण रूपेण श्लोके इतस्ततः पदानि सन्ति, परन्तु यदा वयं गद्यरूपेण अन्वयः कुर्मः तर्हि एतादृशम् अन्वयः करणीयः। अत्र पश्यन्तु आकाङ्क्षाक्रमः। कौ जग्मतुः, तौ जग्मतुः। तौ इत्युक्ते सुदक्षिणा दिलीपौ जग्मतुः। किं कुर्वन्तौ जग्मतुः? पृच्छन्तौ जग्मतुः। कान् पृच्छन्तौ? घोषवृद्धान् पृच्छन्तौ। विकर्मक धातु अस्ति चेत् कर्मद्वयं भवति। कीदृशान् घोषवृद्धान्? उपस्थितान् घोषवृद्धान्। किं कृत्वा उपस्थितान्? आदाय। किमादाय? हैय्यङ्गवीनमादाय उपस्थितान् घोषवृद्धान् पृच्छन्तौ तौ जग्मतुः। So for every stage we can go back and relate to the anvaya. Kani pruchantau, now the main karma comes. Kani pruchantau, yadi namadhyam iti napunsaklinge asti, अतः कानि पृच्छन्तौ नामधेयानि पृच्छन्तौ द्विकर्मक धातु अस्ति चेत् पुनः विकर्म मुख्यकर्म आगच्छति। केषां नामधेयानि? मार्गशाखिनां। कीदृशानां मार्गशाखिनां? वन्यानां मार्गशाखिनां नामधेयानि पृच्छन्तौ तौ दम्पती जग्मतुः। अस्तु, अत्र पश्यन्तु अन्वयः। हैय्यङ्गवीनमादाय उपस्थितान् घोषवृद्धान् वन्यानां मार्गशाखिनां नामधेयानि पृच्छन्तौ तौ जग्मतुः। So understand, everyone understand, I hope. आं महोदय। अस्तु, अत्र इदानीं व्याकरणंशान् वयं पश्यामः। हैय्यङ्गवीनं, यः गोदोहस्य विकारः, यथा मया उक्तं, विकारः यदा वयं क्षीरं प्राप्तवन्तः तस्मात् दधि निर्मीयते, अनन्तरं दध्नः तक्रं भवति, तक्रात् नवनीतं भवति, नवनीतात् घृतं लभ्यते। अतः तत्र विकारः भवति, प्रत्येकस्मिन् पादे विकारः भवति। अकारान्त नपुंसकलिंग हैय्यङ्गवीन इति शब्दः द्वितीया एकवचनम्। आदाय, आङ् इति उपसर्गेण सह दा दाने इति धातोः ल्यप् प्रत्ययः। आददाति इति अपि लट् लकारे भवति, स्वीकरोति। ल्यबन्तमस्ति चेत् अव्ययं भवति। क्त्वा तून् ल्यप् प्रत्यान्त शब्दाः अव्ययानि सन्ति सर्वत्र। घोषवृद्धान्, घोषेषु वृद्धाः, ग्रामेषु वृद्धाः, तान् सप्तमी तत्पुरुषमासः। उकारान्तः पुल्लिंग द्वितीया बहुवचनं घोषवृद्धान्। उपस्थितान्, उप इति उपसर्गेण सह स्था इति धातोः कृतप्रत्ययः तान्। उकारान्त पुल्लिंग द्वितीया बहुवचनं। नामधेयानि, नामन् अधिकं धेय इति कश्चित् प्रत्ययः, इत्युक्ते सामान्यरूपेण नाम एव वयं जानीमः, नामानि इत्युक्ते। अकारान्त नपुंसकलिंग द्वितीया बहुवचनं। पृच्छन्तौ, पृच्छ इति पृच्छ जिज्ञासां धातोः शत्रु प्रत्ययान्त शब्दः तौ। अकारान्त पुल्लिंग प्रथमा द्विवचनम्।
वन्यानां वने भवाः इति तद्धितान्तशब्दः वन्याः तेषां वन प्लस यत इति धातु इति प्रत्ययः अकारान्त पुल्लिंग षष्ठी बहुवचनम् वने भवाः वन्याः तेषां वन्यानां मार्गशाखीनां शाखी इत्युक्ते शाखिनः शाखा येषां सन्ति इति शाखा अधिकम् इनि प्रत्यन्त शाखी शाखीम् इति शब्दः भवति प्रातिपदिकं शाखी इति पुल्लिङ्गशब्दः भवति प्रथमाविभक्तौ एकवचने मार्गशाखिनां मार्गस्य शाखिनः मार्गशाखिनः तेषां षष्ठी तत्पुरुष समास so we are breaking the particular samasta padam margashakhinam into the smallest padam आदौ किं कृतवन्तः शाखिनः इत्युक्ते किं मार्गशाखिनाम् इत्युक्ते किम् अनन्तरं समस्तपदस्य अर्थस्य अवगमनं भवति अस्तु मार्गशाखिनां मार्गस्य शाखिनः तेषां जग्मतुः गम्रो इति धातोः कर्तरि लिट् लकार रूपं परस्मैपदिनः प्रथम पुरुष द्विवचनं तौ तकारान्त पुल्लिंग प्रथमा द्विवचनं सर्वनाम शब्दः अस्तु सन्देहः वर्तते वा अस्मिन् श्लोके न महोदय बहु सम्यक् अवगतम् धन्यवादः भगिनी महोदय एकवारं पाठयति भवन्तः सर्वे अवगन्तुं शक्नुवन्ति इति तर्हि यदा तथा प्रयासः सफलो भवति हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनां कोऽपि वक्तुम् इच्छति वा अनुवदितुम् इच्छति अहं वदामि महोदय एकमेकं कृत्वा वदेयुः सर्वे अहं वदामि वा महोदय पद्मावती भगिनी आदौ आरम्भं करोतु नमस्ते महोदय नमस्ते हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् उत्तमम् अन्य कोऽपि शङ्कर महोदय भवान् वदतु हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् उत्तमम् अत्र द्वितीयं पदं कृपया वदतु एकवारम् उच्चारणं करोतु हय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् अत्र अद्य ध्यानेन पश्यन्तु अत्र घोषवृद्धा नास्ति घोषवृद्धान् अल्पप्राण मा प्राणयोः भेदः चिन्तनीयः यदा गकार भवति अथवा घकार भवति एतस्य प्रयत्नः सम्यक् श्रूयमाणः भवेत् घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ अन्यानां मार्गशाखिनाम् उत्तमम् अन्य कोऽपि वक्तुम् इच्छति नित्या अहं वदामि चन्द्रु महोदय वदतु हय्यङ्गवीनमादाय घोषवृद्धान् उपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् उत्तमम् नित्या वदतु अहं वदामि सुन्दरेश महोदय वदतु हय्यङ्गवीणमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् उत्तमम् नित्या महोदय वदतु हय्यङ्गवीनामादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् पुनः एकवारम्
हैय्यङ्गवीणमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तो वन्यानां मार्गशाखिनाम् वन्यानाम मार्गशाखिनाम्। अद्य किमर्थं किञ्चित् क्लेशः भवति अत्र वन्यानां मार्गशाखिनां वदतु। वन्यानां मार्गशाखिनाम्। मार्गशाखिनाम्। उत्तमम्। अहं वदामि। हाँ वदतु। स्वागतम्। हैय्यङ्गं विनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम्। उत्तमम्। धन्यवादः सर्वेभ्यः। श्लोकम् अग्रिमं श्लोकं पठामः। इदानीं तौ दम्पती मार्गे गच्छतः तयोः अलौकिकी शोभा वर्णयति कविः। काप्यभिख्यातयोरासीद् व्रजतो शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्रा चन्द्रमसोरिव। काप्यभिख्यातयोरासीद् व्रजतो शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्रा चन्द्रमसोरिव। यदा तौ दम्पती गच्छतः मार्गे प्रायः आश्रमसमीपं समागताः, परन्तु तयोः शोभा कीदृशी आसीत् इति कविः वर्णयति। कापि अभिख्या तयोरासीत्। अभिख्या इत्युक्ते सौन्दर्यं, शोभा, अलौकिकी शोभा तयोः आसीत्। यथा व्रजतौ तौ दम्पती गच्छतौ शुद्धवेषयोः इत्युक्ते शुद्धवेषयोः, शुभ्रवेषयोः। यथा कीदृशौ तौ दृश्यते इति कविः कल्पनां करोति। यदा अस्माकं शिशिर ऋतु समाप्तं भवति, अनन्तरं चैत्रमासात् तस्य पूर्णिमायां चित्रा नक्षत्रे चन्द्रमा यदा कान्तियुक्त भवति तादृशमेव तौ दम्पती दृश्येते। अत्र पश्यतु, युगलम् इति वर्णयन् अस्ति कविः। केवलं दिलीपः सुन्दरः अस्ति इति न, अथवा सुदक्षिणा सुन्दरी इति न, परन्तु तयोः युगलं कथम् आसीत्, तयोः युगलयोः शोभा अलौकिकी इति कविः वदति। यथा चन्द्रमा चित्रा नक्षत्रे चन्द्रमायाः शोभा चन्द्रमसः शोभा अलौकिकी वर्तते, तादृशमेव सुदक्षिणा दिलीपयोः शुभ्रवेषयोः शोभा अलौकिकी वर्तते इति कविः वदति। हिमनिर्मुक्तयोर्योगे इत्युक्ते यदा विंटर् समये यदा वयं वदामः शीतकाल भवति, तस्मिन् समये आकाशः किञ्चित् मलिन भवति, शुद्धं न भवति। अतः चन्द्रमसः शोभा न देदीप्यमानं भवति। अनन्तरम् परन्तु यदा सम्पूर्णम् आकाशं शुद्धं भवति, कोऽपि मेघः न भवति, अथवा तस्य आङ्ग्लभाषायां वदामः मिस्ट् इत्युक्ते वदामः, मिस्ट् न भवति, चन्द्रस्य शोभा अलौकिक वर्तते। प्रायशः चित्रा नक्षत्रे चन्द्रमसः शोभा अलौकिकी वर्तते इति कविः अस्मिन् श्लोके वदति। So in this shloka, what Kavi tries to say is, to both the couple is going and they were looking very beautiful and gracious because they were adorning white or bright clothes, and their saundaryam or the beauty or the this was like what? Now the Kavi Upman dadati.
चित्रानक्षत्रे चन्द्रमसः कथम् आसीत्, कथं दृश्यते इति कविः वर्णयति। दैदीप्यमानः भवति, शोभायमानः भवति, तस्य लालिमा अपि भवति, तस्य तेजः अपूर्वः भवति इति कविः वर्णयति। परन्तु केवलं युगलं, केवलं चन्द्रमः अस्ति इति न, चित्रानक्षत्रस्य योगे चन्द्रमसः शोभाः वर्धते इति वदति कवि। यदा सुदक्षिणा दिलीपयोः यदा सुदक्षिणा अस्ति तया सह दिलीपस्य शोभा वर्धते इति कवि वदति। तादृशमेव यदा चन्द्रमा चित्रानक्षत्रे भवति तथा एव तस्य शोभा वर्धते खलु। अभिख्या इत्युक्ते शोभा, सौन्दर्यं, व्रजतोः इत्युक्ते गच्छतो, शुद्धवेषयोः इत्युक्ते शुभ्रवेषयो अथवा उज्ज्वलवस्त्रधारिणौ, हिमनिर्मुक्तयोर्योगे, हिम इत्युक्ते तुषारः, तस्य निर्मुक्तं निर्मूलं भवति, without any ice or any flakes or snow or mist. In that one, after the Shishira Rutu, when we have having the Vasanta Rutu, so in that case, in that time, when the Chandrama is coming in the Chitra Nakshatra, his beauty is excellent, and accordingly, and he defines that beauty with current Sudakshina and Dilipa. अस्तु, पदच्छेदः का करोति? रीटा भगिनी अस्ति वा? रीटा भगिनी सर्वदा मां वदति यत् मां न हावति। काप ध्यानेन पश्यन्तु, अनन्तरं वदतु। काप काप इति पदमस्ति वा? का अपि अभिख्या उत्तमम्। तयोः आसीत् व्रजतोः शुद्धवेषयोः उत्तमम्। हिमनिर्मुक्तयोः योगे चन्द्रमसः इव। उत्तमम्, बहु उत्तमम्। एकवारं पुनः वदतु। हिमनिर्मुक्तयोः अधिकं योगे। अनन्तरं सन्धयः पठामः। रीटा भगिनी संधि वदतु कृपया। अरे कठिन प्रश्न मां न पृच्छतु। सर्वाणि प्रश्नानि मया पृष्टव्यानि खलु। अस्तु, पद्मावती भगिनी वदतु सन्धिः विषये। आं महोदय। का अपि योगेन अत्र इको एणचि एणसन्धिः अस्ति। का अधिकम् अपि यणसन्धिः भवति वा? का अधिकम् अपि न न न न अकसवर्णे दीर्घः, सवर्ण दीर्घसन्धिः। क्षम्यतां महोदय, त्रुटिः। क्षमा न याचे। अनन्तरम् अपि अधिकम् अभिख्या, अत्र इको एणचि एणसन्धिः अस्ति। तयोः आसीत् योजनेन अत्र विसर्ग ससजुषोरुः अस्ति। आसीत् व्रजतोः योजनेन योगः अत्र अस्ति। अत्र झलां जशोन्ते जस्त्वसन्धिः अस्ति। व्रजतोः शुद्धवेषयोः, अत्र विकल्पेन विसर्ग सकारसन्धिः भवति। अत्र व्रजतोः शुद्धवेषयोः यदि पठामः तर्हि हिमनिर्मुक्तयोः योगे योजनेन अत्र ससजुषोरुः विसर्ग रेफः अस्ति। चित्रा चन्द्रमसः इव
योजनेन अत्रापि विसर्गरेफ ससशिशोरुः अस्ति तावदेव सन्देहः उत्तमं भगिनी, उत्तमं भगिनी, धन्यवादः। अत्र पश्यतु, का अधिकम् अपि, कापि अथवा अत्र एकं सवर्ण दीर्घसन्धि अपि कथं लेखितुं शक्यते इति अपि अत्र लिखितम् अस्ति। अवग्रहचिह्नेन माध्यमेन वयं वक्तुं शक्नुमः। अत्र यदा का अधिकम् अपि इति अस्ति, वयं कापि इति लेखितुं शक्नुमः, परन्तु यदा न जानाति, वयं कोऽपि न जानाति, तर्हि यदा कापि, तर्हि क अधिकम् आपि अपि वक्तुं शक्नोति, क अधिकम् अपि वक्तुं शक्नोति, परन्तु सवर्ण दीर्घसन्धि भवति तर्हि सर्वस्मिन् स्थाने कापि एव भवेत्। परन्तु अत्र का अधिकं यदा अवग्रहचिह्नं कुर्मः चेत् अकारस्य, ह्रस्व अकारस्य स्थाने इति सवर्ण दीर्घसन्धि अभवत् इति वयं वक्तुं शक्नुमः। यदा द्विवारं यदा अवग्रहचिह्नानि सन्ति चेत् आकार दृश्यते। क एकवारम् उदाहरणं रूपेण कः आगच्छति अथवा क आगच्छति या पदं स्वीकुर्मः, तर्हि यदा वयं का यदि आ इत्युक्ते वयं तस्य स्थाने वयं द्विवारं स्वीकर्तुं शक्नुमः। सामान्यरूपेण तु अत्र विसर्गस्य लोपः एव भवेत्, आगच्छति इति, परन्तु यदा अकारः एव विसर्ग नास्ति इति चिन्तयतु, अत्र अनन्तरं वयं वक्तुं शक्नुमः। अथवा का अपि आख्याति इति स्वीकरोतु। का अपि आख्याति, यदा आख्याति इति पदम् अस्ति चेत् का अधिकम् अख्याति भवेत् वा क्या अपि आख्याति भवेत् इति वयं न ज्ञातुं शक्नुमः। अत्र एतेन कारणेन बहुषु स्थानेषु वयम् अवग्रहचिह्नं पश्यामः। यदा एक अवग्रहचिह्नं प्राप्नुमः चेत् ह्रस्व अकारस्य स्थानं निर्दिशति, द्विवारं प्राप्नुमः चेत् आकारस्य स्थानं निर्दिशति। सर्वत्र पूर्वरूपसन्धि नास्ति। वयं यदा अवग्रहचिह्नं पश्यामः चेत् पूर्वरूपसन्धि एव भवेत् इति नास्ति। सवर्णदीर्घः अस्ति चेत् तस्मिन्नपि वयम् एतादृशानि उदाहरणानि प्राप्तुं शक्नुमः। अत्र कापि अधिकम् अभिख्या यणसन्धिः, तयोः अधिकम् आसीत् विसर्गस्य रेफादेशः, आसीत् अधिकं व्रजतोः जष्ट्वसन्धिः, हेम निर्मुक्तयोः, अत्र हेम नास्ति हिम, हेम निर्मुक्तयोः अधिकं योगे विसर्गस्य रेफादेशः, चन्द्रमसोः अधिकम् इव विसर्गस्य रेफादेशः। अस्तु महोदय, क्षम्यतां, सन्देहः आगच्छति अत्र। वदतु। चन्द्रमसोरिव किञ्चित् विवरणं करोति वा महोदय? चन्द्रमसः इव योगेन चन्द्रमसोरिव भवति वा? अत्र द्विवचनम् अस्ति, चन्द्रमसः चन्द्रमसोः। अत्र यथा अत्र चित्रा चन्द्रमसः इति पदमस्ति खलु, चित्रा चन्द्रमसः इति समस्तपदमस्ति, तस्य द्विवचनं चन्द्रां चन्द्रमसोः इति। धन्यवादः महोदय। चन्द्रमसः चन्द्रमसोः, चन्द्रमसोः अधिकम् इव विसर्गस्य रेफादेशः। यथा शिशिरस्य अनन्तरं चैत्रस्य पूर्णिमायां चित्रा पूर्णचन्द्रयोः योगे सति अलौकिकी शोभा भवति, तथा शुभ्रवेशयोः सुदक्षिणादिलीपयोः अलौकिकी शोभा आसीत् इति। अवगम्यते वा? शङ्का नास्ति खलु? यदा शिशिर ऋतुः पर्यवसितः भवति, समाप्तं भवति, तदा चैत्रपूर्णिमायां
चित्रा नक्षत्र पूर्ण चंद्रयोः योगे सति किंचित अलौकिकं सौंदर्यं भवति. So please mark here that चित्रा नक्षत्र तथा चंद्रमा, not only chandrama but there is two condition. There has to have a chitra nakshatra, and in that chitra nakshatra the abha or the shine of the moon. So yoge sati kinchita alaukikam saundaryam bhavati. Himarahityaat, so without snow or cold or mist, anayoho kantihi pravruddha bhavati. So when the Shishir Rutu gacchati tasmin samaye हिमना भवति. अस्मिन् उत्तरदिशि वयं गच्छामः चेत् तस्मिन् समये स्नो भवति, तुषारः यदा वयं वदामः, तुषारयुक्तः वायुः भवति, आकाशः भवति. तस्मिन् समये चन्द्रमा सम्यक् रूपेण न दृश्यते, तस्य कान्ति तस्य आभा न दृश्यते. अतः यदा तुषारः न भवति तस्मिन् समये चंद्रमसः आभा सम्यक् दृश्यते. परन्तु यदा चित्रा नक्षत्रे यदा चंद्रमा आगच्छति चेत् तत्र आभा इतोपि अधिकं भवति. एवमेव शुभ्रवसनयोः व्हाइट क्लोथ और ब्राइट क्लोथ सुदक्षिणा दिलीपयोः रमणीयता वर्णिता अस्ति अत्र. English meaning: as they journeyed on, clad in the bright apparel, an indescribable beauty was visible in them, like that in the conjunction of constellation Chitra with the moon when freed from the mist of the winter. Okay. Now, for the Anvaya purpose, we'll take the Vakya Vishlešanam and Vibhakti. Now, I would request you to do, anyone to do by yourself and see whether we can do it or not. Kapya bhikhyaatayorasit prajato shuddha veshayoho himanirmuktayor yoge chitra chandramasoriva. So, atra padachhedah pashyantu. Anantaram tasmat akamsham nirmapayatu. का करोति एतावत् पर्यन्तं यया न कृता अथवा येन न कृता ते कृपया हस्तम् उन्नयतु. अन्यथा पद्मावती भगिनी आह्वयामि. म्यूट् अस्ति भगिनी, अन्म्यूट् भवतु. हाँ, अहं वदामि. आकांक्षा, हाँ आम्, आकांक्षा प्रयासं करोमि महोदय. हाँ करोतु. तयोरासीत् अत्र प्रथम महोदय हाँ वदतु. अत्र क्रियापदम् आसीत् प्रथमपङ्क्त्याः क्रियापदमस्ति आसीत् अस्ति. आसीत् का आसीत् आदौ आकांक्षा न करणीया. आदौ वाक्यविश्लेषणं तथा विभक्ति. वयं पदानि चिन्वामः. विभक्ति का क्रियापदं किम् इति वयं ज्ञातुम् इच्छामः. आं महोदय, अत्र एकैकं पदं स्वीकृत्य वदामि. का का आकारान्त स्त्रीलिंग प्रथमा विभक्ति अस्ति. केवलं विभक्ति एव. अच्छा, का प्रथमा वयं क्रियापदं ज्ञातवन्तः यत् आसीत् इति क्रियापदमस्ति. इदानीं प्रथमा विभक्तौ कानि कानि पदानि सन्ति? प्रथमा विभक्तौ का, अभिज्ञा, तावदेव महोदय. प्रथमा विभक्ति इतोपि अभिज्ञा. द्वितीया विभक्ति
द्वितीया विभक्त्यां नास्ति महोदय। तृतीया विभक्ति अपि नास्ति। चतुर्थी विभक्ति अपि नास्ति। नास्ति। षष्ठी विभक्ति अस्ति। तयोः व्रजतोः शुद्धवेषयोः हिमनिर्मुक्तयोः चित्राचन्द्रमसोः। उत्तमम्। इव इति अव्ययपदम्। अव्ययम् अपि अव्ययमस्ति। इति पश्यतु। विभक्तिः प्रथमा विभक्तौ का तथा अभिख्या इति पदानि। षष्ठी व्रजतोः तयोः शुद्धवेषयोः चित्राचन्द्रमसोः हिमनिर्मुक्तयोः। सप्तमी इत्युक्ते योगे इति सप्तमी। अव्यये अस्ति अपि तथा इव। अन्वयार्थ वयं पश्यामः। पदानां विवरणं तथा अर्थं। व्रजतोः इत्युक्ते गच्छतोः। शुद्धवेषयोः उज्ज्वलवस्त्रधरयोः। तयोः सुदक्षिणादिलीपयोः। हिमनिर्मुक्तयोः तुषारविहीनयोः निर्मलयोः। निर्मलम् अभूत्। तुषारेण त्यक्तोः। चित्राचन्द्रमसोः इव। चित्रानक्षत्रस्य च पूर्णचन्द्रस्य च। चित्राचन्द्रमसोः इव। चित्रानक्षत्रस्य च पूर्णचन्द्रस्य च। चैत्रपूर्णिमायां यदा सम्पूर्णं चन्द्रमा दृश्यते तादृशं योगे सति सप्तम्याः प्रयोगः संगतौ सति कापि anirvachaniya, inexpressible. So what a beauty, what a shobha. When we say that expression, we are not asking any question, but we are just we're doing that exclamation mark. What a beauty in that sense. Kapi bhikhya tayoho asid in that sense. Abhikhya asid, shobha asid. Astu. Prashnaha santi chet prucheyuhu. Anirvachaniya ityarthi. Which cannot be expressed. Here in the expressive state, we are not asking any question. Kapi bhikhya tayo asid iti question nasti atra. Is just exclamation. Kidrishi tayoho shobha asti asid iti. What a beauty they were giving. Whatever their beauty was, it is just an exclamation mark. In Angla bhashayam vayam etadrishani prayogani vayam prayogan kurmah. Astu. Atra चित्रमाध्यमेन आकांक्षाक्रमः कृतम्. दृष्ट्वा कोऽपि कर्तुं शक्नोति वा? अत्र पश्यतु. अत्र कीदृशा आसीत्. कीदृश अभिख्या कीदृश तयोः. अत्र पश्यतु. आसीत् इति क्रियापदं. का आसीत्? अभिख्या आसीत्. कीदृशी अभिख्या? कापि अभिख्या. कदा आसीत्? योगे. In the yugalam, not separately, but jointly. Kada asit yoge. Kayoho yoge, tayoho yoge. Kidrishayoho tayoho vrajatoho. Punah kidrishayoho shuddha veshayoho. Kayoho yoge iva. Now upama dadati.
चित्राचन्द्रमसोः योगे इव। कीदृशयोः चित्राचन्द्रमसोः इव हिमनिर्मुक्तयोः। So here the Kavi giving the upama to the Sudakshina and Dilipa. That couple, the Dampati, how they were looking as a couple. They were just like looking like a Chandrama in the Chitra Nakshatra, just after the finishing or the ending of the Shishirutu. Astu Anvayaha Vrajatoho Shuddhaveshayoho Tayoho Yoge Himarirmuktayoho Chitra Chandramasoho Yoge Iva Kapi Abhikhya Asi. व्याकरणंशाः समासाः शुद्धवेशयोः शुद्धः वेशः ययौ तौ शुद्धवेशौ तयोः बहुव्रीहि समासः उकारान्त पुल्लिंग षष्ठी द्विवचनम् हिम निर्मुक्तयोः हिमेन निर्मुक्तौ हिम निर्मुक्तौ तयोः तृतीया तत्पुरुष समासः उकारान्त पुल्लिंग षष्ठी द्विवचनम् चित्रा चंद्रमसोः चित्रा च चंद्रमाः च चित्रा चंद्रमसौ तयोः। पद्मावती भगिनी अवगच्छति वा? चित्रा चंद्रमसोः कथम आगच्छति? चित्रा च चंद्रमाः च चित्रा चंद्रमसौ प्रथमा विभक्तौ द्विवचनं तस्य षष्ठी द्विवचनं तयोः। इतरेतर द्वन्द्व समासः सकारान्त पुल्लिंग षष्ठी द्विवचनम् व्रजतोः व्रज व्रजगतौ इति धातोः शत्रुप्रत्यांत शब्द तयोः तकारान्त व्रजत इति शब्दः षष्ठी द्विवचनं पुल्लिंग तयोः दकारान्त तद सर्वनाम शब्दः पुल्लिंग षष्ठी द्विवचनम् अपि इव अव्यये भवति। योगे अकारान्त पुल्लिंग सप्तमी एकवचनम् का किम इति सर्वनाम शब्द स्त्री प्रथमा विभक्तौ एकवचनम् अभिख्या आकारान्त स्त्रीलिंग शब्द प्रथमा एकवचनम् अस आसीत् इति अस भुवि धातोः कर्तरि लङ् लकारे परस्मैपदिनः प्रथम पुरुष एकवचन रूपम्। एतस्मिन् कापि शंका अस्ति? हाँ वदतु, अन्म्यूट् करोतु। आं महोदय, अत्र शंका नास्ति। एतदपि चलति वा इति। हिमनिर्मुक्तयोः हिमेन निर्मुक्तौ तयोः अस्ति किल। अत्र हिमेन निर्मुक्तः सपोज हिमात् अपि चलति वा न चलति वा अपादानमेव अस्ति किल। अत्र हिमात् अपि चलति वा हिमेन एव कंपल्सरी? एतादृशानि प्रश्नाः सर्वत्र भवेयुः। कदा पंचमी भवति कदा तृतीया भवति एतस्मिन् विषये शंका सर्वदा स्यात्। बहुषु स्थानेषु वयं दृष्टवन्तः। भवति एव। अस्माकं विवक्षा का इति वक्तुं शक्नुमः। यदा परीक्षा कृते नास्ति चेत् वयं वक्तुं शक्नुमः। यदा परीक्षा कृते लेखितुं आवश्यकं चेत् यत् पुस्तके लिखितमस्ति तादृशमेव लिखेयुः सर्वे। अस्तु महोदय, धन्यवादः। अन्यथा अस्माकं यदा अवगमनाय कर्तुम् इच्छति चेत् उभौ अपि शक्यते। धन्यवादः महोदय, तदेव मम सन्देहः। हरि ओम् महोदय। स्वागतं युगल महोदय। का प्रथमा का सर्वनाम अस्ति स्त्री एवं अभिख्यापि मत जो कि आकारं प्रथमा एकवचन आसीत् तत्र मध्ये का आसीत् मत जो कि और अभिख्या मत जो एडजेक्टिव अस्ति किम्? अभिख्या इत्युक्ते शोभा। हाँ तो एडजेक्टिव सौन्दर्यं। का अभिख्या आसीत् सम्यक् अस्ति। अत्र कापि अभिख्या आसीत् इति समस्त अत्र पदानि सन्ति।
अस्तु अस्तु Angla Bhashayam, when we say what a beauty, that sense, we are not asking question, we are just exclaiming the beauty. We are appreciating the beauty. Astu. What a beautiful, what a beautiful sight or what a beautiful couple. right. But we are not asking question here. We are just referring or we are just appreciating their beauty. What appreciate? हाँ. काप्यभिख्यातयोरासीद् व्रजतुः हिमनिर्मुक्तयोर्योगे चित्राचन्द्रमसोरिव. कोऽपि अनुवक्तुमिच्छति वा? वक्तुमिच्छति चेत् वदेयुः. महोदय अहं वदामि. यदा यावत्पर्यन्तं वीडियो न उद्घाटयति कथम् अहं जानामि यत् के का वक्तुमिच्छति. अहं वदामि. वदतु. काप्यविख्यातयोरासीत् व्रजतोः शुद्धविषयोः विषय नास्ति शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्राचन्द्रमसोरिव. पुनः एकवारं वदतु. काप्यविख्यातयोरासीद् व्रजतोः शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्राचन्द्रमसोरिव. अत्र ध्यानेन शनैः शनैः वक्तव्यम्. अस्माभिः कुत्रापि न गन्तव्यम् इदानीं. तर्हि यदा वयं श्लोकान् पठामः तर्हि सम्यक् अस्माकं मनसु अपि किञ्चित् सन्तोषं जनयति तादृशमेव पठनीयम्. We are just not reciting for other people just for the sake of reciting. We are reciting the shloka for ourselves, our santosha. So let us try and do the best possible we can. Okay. Kapya bhikhyatayorasid vrajato shuddhaveshayoh himanirmuktayor yoge chitra chandramasoriva. अस्तु. इदानीं शंकर महोदय भवान् पठितुम् इच्छति? आं महोदय. काप्यविख्यातयोरासीत् व्रजतो शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्राचन्द्रमसोरिव. उत्तमम्. अन्य कोऽपि? पद्मावती भगिनी. काप्यविख्यातयोरासीत् व्रजतोः शुद्धवेषयोः. पद्मावती भगिनी वदतु. आं महोदय. चित्राचन्द्रमस इतोपि किञ्चित् सन्देहमस्ति महोदय. विवरणं चित्रा च चन्द्रमसः च चन्द्रमसः व्युत्पत्तिः चन्द्रमस् इति सकारान्त शब्द. चन्द्रमा इति प्रथमा विभक्तौ चन्द्रमा भवति. तर्हि चित्रा चन्द्रमा न प्रथमा विभक्तौ न आगच्छति. प्रातिपदिकं किम् अस्ति? चन्द्रमस इति प्रातिपदिकम्. इदानीं चित्रा च चन्द्रमस चन्द्रमा च अथवा चन्द्रमसौ इति भवति. द्वन्द्वसमासं वयं कुर्मः. इतरेतर द्वन्द्व. आमां महोदय. परन्तु सन्देहविषये इतोपि किञ्चित् सन्देहमस्ति. चित्रा चन्द्रमस् सकारान्तशब्दमस्ति. चन्द्रमा चित्रा चन्द्रमा द्विवचनं षष्ठी द्विवचनं. न अत्र भवती चन्द्रमा इति प्रथमा विभक्तौ वदति खलु. चन्द्रमा इति तु प्रथमा विभक्तौ, चन्द्रमस् इति द्वितीया विभक्तौ. चन्द्रमा चन्द्रमसौ चन्द्रमसः इति रूपाणि भवन्ति. द्वितीया विभक्ति न द्विवचने चन्द्रमा चन्द्रमौ चन्द्रमसौ चन्द्रमा प्रथमा एक वचने प्रथमा विभक्ति एक वचने चन्द्रमाः. चन्द्रमसौ चन्द्रमसः.
तर्हि चित्रा चन्द्रमसौ इति द्वन्द्वसमास प्रथमा विभक्ति रूपं भवति। चित्रा चन्द्रमसौ द्विवचने भवति। इदानीं तस्य षष्ठी कथं भवति? चित्रा चन्द्रमसोः चित्रा चन्द्रमसयोः भवति इति। अस्तु महोदय, धन्यवादः। चित्रा चन्द्रमस इति रूपं अस्ति चेत् मसयोः भवति किल इति मम सन्देहः। महोदय, चित्रा किं सूचयति अत्र? अत्र अहं चिन्तयामि महोदय, चित्रा अत्र पश्यन्तु, चन्द्रमाः चन्द्रमसौ चन्द्रमसः इति प्रथमा विभक्तौ रूपत्रयम्। एकवचनं चन्द्रमाः चन्द्रमसौ चन्द्रमसः प्रथमा विभक्तौ। तर्हि यदा वयं प्रथमा विभक्तौ तस्य द्वन्द्वसमासः कुर्मः तर्हि चित्रा च चन्द्रमस च अथ चन्द्रमसौ, चित्रा चन्द्रमसौ इति रूपं भवति द्वन्द्वसमासे प्रथमा विभक्तौ। आम् महोदय। चन्द्रमसौ षष्ठी कथं भवति? चन्द्रमसौ नति, चन्द्रमसोः। न भवान् उक्तवान् किल चन्द्रमा चन्द्रमसौ चन्द्रमसः। हा, द्विवचने अस्ति, चन्द्रमसौ इति द्विवचने अस्ति। केवलं चन्द्रमसौ स्वीकुर्मः तर्हि षष्ठी द्विवचनं किं भवति? चन्द्रमसोः। चन्द्रमसोः वा? धन्यवादः। सप्तमी चन्द्रमसि चन्द्रमसोः चन्द्रमसुः। अत्र षष्ठी विभक्ति द्विवचनम् अस्ति किं? हाँ, षष्ठी द्विवचन। एकं कुर्मः वा श्लोकं? समयः अस्ति, झटिति वयं समापयामः। समयः अस्ति चेत् अग्रे गच्छामि। गच्छतु भवान् अग्रेसरः। अस्तु, दम्पती आदौ गच्छति। प्रायः वसिष्ठस्य आश्रमं प्राप्तवन्तौ तौ दम्पती। तस्मिन् समये राजा स्वपत्न्यै मार्गे उपस्थितानि वस्तूनि दर्शयति। यदा मृगाः भवन्ति, वृक्षाः भवन्ति मार्गे, पुनः तस्य आकाशे सारसाः सन्ति। पुनः यदा तडागः आगच्छति तेषु अरविन्दान् अथवा कमलानि भवन्ति, तान् अपि दर्शयति। यदा सः दर्शयन् अस्ति तस्मिन् समये सः कियान् मार्गं समाप्तम् इति स तस्मिन् मनसि नागच्छति। कियान् मार्गः अवशिष्टः इति अपि सः न जानाति। इदानीं अत्र कविः पदद्वयं प्रयोगं करोति। साक्षात् कवेः पदचयनं कृपया पश्यन्तु। एकवारम् अहं श्लोकं वदामि। तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधूपमः। तत्तद्भूमिपतिः पत्न्यै दर्शनः प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधूपमः। स्वयमेव प्रियदर्शनः, तस्य दर्शनः एव प्रियः अस्ति दिलीपस्य, परन्तु सः तस्याः पत्न्यै अन्यवस्तूनि दर्शयति। यत् इदं तडागः अस्ति, वृक्षमस्ति, आकाशे दयमानसारसाः सन्ति। इदानीं पुनः सः बुधोपमः पण्डितः अस्ति, परन्तु यत् सः दर्शयति तस्मिन् समये कियान् मार्गः गच्छति सः न ज्ञातुं शक्नोति। अतः
पंडितः अपि अस्ति परन्तु स न बुबुधे इति कवि वदति। प्रियदर्शनः सत्यपि सः पत्न्यै अन्यत् वस्तूनि दर्शयन् अस्ति। द opposite द पदचयनम् अत्र अलङ्कारः अनुप्रासः अलङ्कारः वर्तते। दर्शयन् प्रियदर्शनः दर्शनं दर्शय दर्शन इति द्विवारं। बुबुधे बुधोपमः सः एव बुद्धिमान् पंडितः परन्तु सः अपि विस्मृतवान् यत् कियान् मार्गः गच्छत् इति। तत्तत् भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधोपमः। अत्र पदच्छेदः लिखितः। तत्तत् भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितम् अध्वानं बुबुधे न बुधोपमः। एकमेव सन्धि अत्र तत्तद् भूमिपतिः, अत्र तद् भूमिपतिः जष्ट्व सन्धिः अस्ति। अत्र सामान्यार्थः वयं पश्यामः। सुन्दरशरीरः पण्डितसमानः स पृथ्वीपति राजा दिलीपः मार्गे पत्न्यै अद्भुतं वस्तु जातं दर्शयति स्म। वस्तूनाम् अवलोकने रतः सः कियत् दूरं वयं समागताः इति एव न ज्ञातवान्। So how much road they have cut off or how much they have cleared, they just forgotten by just viewing the scenery coming in the on their highway or their road, or by meeting the people in the villages. So they forgot how much we have to travel further or how much we have covered till now. अस्तु, भावार्थः पश्यामः। राजा दिलीपः मनोहरकायः आसीत्। सः एव प्रियदर्शनः। प्रियं दर्शनः यस्य सः प्रियदर्शनः। सः विदुषा समानः आसीत्। बुधोपमः एवं पृथ्वीपतिः आसीत् सः दिलीपः। मार्गे गमनसमये यद्यत् वस्तु जातं दृश्यते स्म तत् सर्वं पत्न्यै सुदक्षिणायै दर्शयन् अतिगतं मार्गम् एव विस्मृतवान्। अतिगतम् इत्युक्ते the already traveled marga, which they have already covered the distance. He forgotten how much they have covered and how much to cover, still left to cover. अर्थात कियत् दूरम् आगतम् इति एव न अवगतवान्। मनोहरगात्रः सः विदुषा किम्? विदुषा समानः। विदुष सः दिलीपः तृतीया विभक्ति विदुष इति सकारान्त शब्द। धन्यवादः। ओके। यदा समान इति सदृशं समानः इति पदं भवति चेत् तृतीया विभक्ति अथवा षष्ठी विभक्ति भवेत्। धन्यवादः। महोदय वस्तु जातं किम् अस्ति? यत् यत् मार्गे आगच्छति वस्तूनि भवति, यदा वृक्षा भवति या मार्गे आकाशे डयमानाः पक्षिणः सन्ति तर्हि मृगाः भवन्ति, एतादृशानि यत् वस्तूनि आगच्छति मार्गे तानि दर्शयति इति। पुनः एकवार scene scenery or whatever that comes in the road while they were traveling. मनोहर गात्रः बुधसदृशः सौम्यः पृथ्वीपतिः स्वभार्यायै सुदक्षिणायै मार्गस्थानाम् अद्भुतदर्शनीयानां वस्तूनां दर्शने तथा मग्नः यतः सः यात्राक्लान्तिम् अपि न अनुभूतवान्। There is a further to that. So how much they have traveled, he doesn't know, and how much they were tired, that also he forgotten. Now, engaged in showing this thing and that thing, itastatah atra tatra vastuni santi,
तानि दर्शयन् सः विस्मृतवान् इति। Various curiosities of the road to his spouse, the Lord of the earth, Bhumipatihi, of amiable appearance, Darshana Priya Darshanaha, and worthy to be compared with Buddha, Budhopamaha, Buddha Upama Yasya Saha Budhopamaha, was not even aware of the whole distance travelled so far. Now, Vakya Vishreshanam Bhaktihi, क्रियापदम बुबुधे। अत्र बुध इति धातोः लिट् लकार प्रयोगः। प्रथम पुरुष एक वचनम्। प्रथमा विभक्तौ कानि कानि पदानि सन्ति? भूमिपतिः, प्रियदर्शनः, बुधोपमः, दर्शयन्। एतानि सर्वाणि पदानि भूमिपतिः इत्युक्ते राज्ञः दिलीपस्य विशेषणानि सन्ति। द्वितीया तत्तत् अध्वानं लङ्घितम्। चतुर्थी पत्न्यै अव्ययं न अपि। दर्शयन् इति प्रथमा विभक्ति अस्ति। हाँ, दर्शयत् इति प्रातिपदिकं पुल्लिङ्गे दर्शयन्, दर्शयन्तौ, दर्शयन्तः। आम्, नकार भवत् शब्दवत्, भवत् शब्दवत्, भवान्, भवन्तौ, भवन्तः। आमां। Mother compared with Buddha. Buddha क्या? Buddhopama. Buddhopama. बुधोपमा पंडितः विद्वानः। बुधः उपमा यस्य सः बुधोपमः, पंडितः विद्वानः। प्रियदर्शनः मनोहर वपुः। वतुः इत्युक्ते वपुः शरीरं, देहं। यः मनोहर अवलोकनम्, अवलोकनः सम्यक्ताम्। बुधोपमः सौम्यः पंडिततुल्यः। भूमिपतिः पृथ्वीनाथः भूपतिः। तत्तत् तत्तत् अद्भुतं दर्शनीयं वस्तु पत्न्यै दर्शयन्, भार्यायै दक्षिणायै संदर्शयन्, वर्णयन्, सम्यक् रीत्या दर्शयति। लङ्घितम् अतिक्रान्तम्, अध्वानम् अपि मार्गम्। अध्वानम् इत्युक्ते मार्गं। न बुबुधे, न ज्ञातवान्। So when there is this type of nakaratmak prayoga is there, so the akanksha always goes with nakara, always goes with the kriyapadam. Na bubudhe, kim athva ka na kah na bubudhe, bhumipatihi dilipah na bubudhe iti. So naka na will not be separately used, but it will be used with the kriyapadam itself. आकांक्षा क्रमः पश्यामः। न बुबुधे, कः न बुबुधे? भूमिपतिः न बुबुधे। कीदृशः भूमिपतिः? प्रियदर्शनः। पुनः कीदृशः भूमिपतिः? बुधोपमः। कं न बुबुधे? अध्वानम् अपि न बुबुधे। कीदृशम् अध्वानं? लङ्घितम् अध्वानं, which has already been traveled. किं कुर्वन्? दर्शयन्। किं दर्शयन्? तत्तत् दर्शयन्। कस्यै? पत्न्यै दर्शयन्। अध्वानं लङ्घितम् अध्वानं न बुबुधे। अत्र चित्रं पश्यतु। बुबुधे इति लिखितमस्ति। न इति यदा प्रतिषेधः भवति चरि समान समये एव उपयोगं करणीयम्। अत्र लिखितमस्ति, पश्यन्तु सर्वे। अवगन्तुं शक्नुवन्ति खलु? अहं लिखित्वा प्रेषयिष्यामि। यदा एतावत्पर्यन्तं 30 श्लोकानां मया प्रेषितमस्ति, अनन्तरं यदा वयम् षष्टिपर्यन्तं समापयामः चेत् पुनः 30 श्लोकानां विवरणम् अहं प्रेषयिष्यामि। त्र बुबुधे इति क्रियापदमस्ति। न बुबुधे, कः न बुबुधे? भूमिपतिः न बुबुधे। कीदृशः भूमिपतिः? प्रियदर्शनः। बुधोपमः न बुबुधे। किं न बुबुधे? अध्वानं।
पुनः कीदृशम् अध्वानं लङ्घितम् अध्वानम् अपि न बुबुधे इति। तत् तत् दर्शयन् किं कुर्वन् दर्शयन् न बुबुधे किं दर्शयन् तत् तत् दर्शयन् इति। प्रियदर्शनः बुधोपमः भूमिपतिः पत्न्यै तत् तत् दर्शयन् लङ्घितम् अध्वानम् अपि न बुबुधे। अस्तु। तो अध्वानम् इति नपुंसकलिङ्गे अस्ति। अध्वानं नकारान्त पुल्लिंग शब्द अध्वानम् अध्वान् इति शब्द अध्वन् शब्द नकारान्त पुल्लिंग शब्द द्वितीया विभक्ति। प्रियदर्शनः प्रियं दर्शनं यस्य सः बहुव्रीहि समासः। अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम्। बुधोपमः बुधः उपमा यस्य सः उपमा उपमानं स्यात् इति अमरः। सो उपमा एव उपमानम्। अकारान्त पुल्लिंग प्रथमा एकवचनम् बुधोपमः। भूमिपतिः पतिः पाति रक्षति इति पतिः। आदौ वयं भूमिपतेः इति पदस्य विवरणं कुर्मः। पतिः इत्युक्ते किं? पाति अथवा रक्षति इति पतिः। भूमिपतिः भूमेः पतिः षष्ठी तत्पुरुषमास यतो हि राजा भूमिं रक्षति पालयति। कारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम्। तत् इति दकारान्त तत् सर्वनाम शब्द नपुंसकलिंग द्वितीया एकवचनम्। पत्न्यै ईकारान्त पत्नी शब्दः स्त्रीलिंग चतुर्थी एकवचनम्। दर्शयन् तकारान्त दर्शयत् इति शब्दः पुल्लिंग प्रथमा एकवचनम्। दृश् इति धातोः अधिकं शत्रुप्रत्ययः। लङ्घितं कारान्त लङ्घित शब्द पुल्लिंग द्वितीया एकवचनम्। लघी इति धातोः अस्ति चुरादिगणस्य धातोः कृतः प्रत्ययः। अध्वानं नकारान्त पुल्लिंग द्वितीया एकवचनम् अध्वन् इति शब्दः। बुबुधे बुध अवगमने इति धातोः कर्मणि लिटि आत्मनेपदिनः प्रथम पुरुष एकवचनम्। दर्शयन् रक्षति किम् अस्ति? पाति रक्षति पाति इत्युक्ते रक्षति। रक्षति पाति मीन्स् पालयति पालयति। अस्तु। दर्शयन् दृश् प्रेक्षणे अधिकं दृश् णिच् प्रत्यय शत्रुप्रत्ययान्त स्वरूपम्। तकारान्त दर्शयत् शब्द पुल्लिंग प्रथमा एकवचनम्। अवगन्तुं शक्नुवन्ति वा सर्वे? एतावत् पर्यन्तं त्रीन् श्लोकान् वयम् अधीतवन्तः। प्रश्नाः सन्ति चेत् पृच्छेयुः अनन्तरम् अथवा समापयामः। कोऽपि वक्तुम् इच्छति वा? अहं वदामि। श्लोकं वदतु। एकवारम् अहं वदामि अनन्तरं सर्वे एकमेकं कृत्वा वदेयुः। तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधे न बुधोपमः। तत्तद्भूमिपतिपत्ने दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं। अपि लङ्घित लङ्घित नास्ति लङ्घित अपि लङ्घितमध्वानं बुबुधे न बुधोपमः। अन्य कोऽपि? तत्तत् भूमिपतिः पत्ने दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधे न बुधोपमः। उत्तमम्। अन्य कोऽपि?
तत्तद्भूमिपतिः पत्नै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधे न बुधोपमः। उत्तमम्। ऊर्मि भगिनी भगिनी वक्तुम् इच्छति वा? अहं वदामि। तत्तद्भूमिपतिः एक निमिषं सुन्दरेश महोदय, एक निमिषम्। ऊर्मि भगिनी वदति, वदतु। दम्पत्योराश्रमगमनं प्रयाणं कृतं तत् न श्रूयते भगिनी, कृपया। वदतु। इदानीं वदतु। इदानीं श्रूयते? श्रूयते भगिनी, वदतु। तद्भूमिपतिपत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुभुधेन बुधोपमः। अत्र सामान्यरूपेण वयं पदच्छेद न केवलं श्लोकम् अहं किञ्चित् वक्तुम् इच्छामि। सामान्यरीत्या ये जनाः हिंदी भाषायाम् अथवा तस्य उच्चारणं न जानन्ति अथवा ये हिंदी न अवगन्तुं शक्नुवन्ति, तेषां मातृभाषा न आसीत् न सन्ति, सामान्यरूपेण एतत् दोषः कुर्वन्ति एव। अत्र लघुस्वर कथं भवति अथवा दीर्घ कथं भवति एतत् अस्माभिः विचारं करणीयं। तत्तत् भूमिपति इति न वक्तव्यं खलु, अत्र दीर्घ इकारान्त नास्ति। तत्तत् भूमिपतिः, भूमिपतिः, भूमिपति इति नास्ति। भूमेः पति। न, what I am trying to say is we have to disclaim distance between the hrasva ikara and dirgha ikara, hrasva ukara and dirgha ukara. Samanyaritya, and apart from the alpa prana and mahaprana. So tattat bhumipatihi, we are not saying bhumipati, no, bhumipatihi, tattat bhumipatihi, but bhumi bhu asti khalu, bhumipatihi nasti, bhumipatihi dirgha ikarant, dirgha ukarant asti, tattat bhumipatihi patnyai darshayan priyadarshanaha, atra priyadarshanaha न स्यात्, दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधे न बुधोपमः। वदामि महोदय। वदतु शङ्कर महोदय। तद्भूमिपतिपत्नी दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधे न बुभोपमः। उत्तमम्। वयम् अभ्यासं कुर्मः, किञ्चित् समयः अपि भवति, परन्तु यदा वयं श्लोकानां सम्यक् उच्चारणं कर्तुम् इच्छामः चेत् एतादृशानां प्रयोगाः मनसि निधाय वक्तव्यं खलु। ह्रस्वस्य दीर्घ उच्चारणं न भवेत्, दीर्घस्य ह्रस्व उच्चारणं न भवेत्, अल्पप्राणस्य महाप्राण तथा महाप्राणस्य अल्पप्राण उच्चारणं न भवेत्। अस्तु, एवं मनसि निधाय वयं श्लोकानां पारायणं कुर्मः। अस्तु, तर्हि अग्रिमे वर्गे पुनः मिलिष्यामः। धन्यवादः। धन्यवादः महोदय। धन्यवादः। बहु धन्यवादः।